ॐ श्री गणेशाय नमः। श्री वरदनारायण स्तोत्र। पद्मासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालनतत्पराय नारायणाय बदरीपतये नमोऽस्तु। ध्यानस्थिताय सरसीरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु। सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोऽस्तु। व्यासोद्भवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण पुनराहितविग्रहाय नारायणाय बदरीपतये नमोऽस्तु। लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्यार्चिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु। नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोऽस्तु। गोविन्द माधव मुकुन्द नितान्तकान्त नाम प्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोऽस्तु। नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोऽस्तु। गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईजाय लोकगुरवे गरुडध्वजाय नारायणाय बदरीपतये नमोऽस्तु। कौमोदकी दर सुदर्शन नन्दकादि दिव्यायुध प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोऽस्तु। रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय शुभेक्षणाय शुद्धात्मने करणकार्यकृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु। प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे नतवत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोऽस्तु। स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः संजीवकाय जनकाय च पालकाय। नारायणाय बदरीपतये नमोऽस्तु। तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु। भो पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु सदैव मनः प्रसन्नं नित्यं मदीय रसनाग्ररसाङ्गणेऽस्मिन् नारायणाय बदरीपतये नमोऽस्तु। श्रीलक्ष्मीनारायणस्तोत्र। चक्रं विद्यावरघटगदादर्पणं पद्मयुग्म दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभ गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतु वः पीतकौशेयकान्तम् शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिवर्याड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभावभपुर्धराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम्। इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुष्मिकसुखं भुक्त्वा स लभते मृतम्। अथ श्री पुरुषसूक्तम्। हरिः ॐ। सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात्। स भूमिं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलम्। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति। एतावानस्य महिमातो जायाश्च पूरुखः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदेत पुरुखः पादोऽस्येहाभवत पुनः। ततो विख्वं व्यक्रामत्साशनानशने अभि। ततो विराड जायत विराजो अधिपूरुखः। स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः। तस्मादज्ञात् सर्वहुतः संभृतं प्रेखदाज्यम्। पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च ये। तस्मादज्ञात् सर्वहुतः ऋचः सामानि जग्निरे छन्दांसि जग्निरे। तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः। गावो ह जग्निरे तस्माज्जाता अजावयः। तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः। तेन देवा अयजन्त साध्या ऋखयश्च ये यत्पुरुखं व्यदधुः। कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद् बाहु राजन्यः कृतः। ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तर्क्षगुं शीर्ष्णोद्यौः समवर्तत। पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् कल्पयन्। यत्पुरुषेण हविषा देवा यज्ञमतन्वत। वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्वहिः। सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः। देवा यद्यगुं तन्वाना अवधग्नन् पुरुषं पशुं। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। पद्मासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालनतत्पराय नारायणाय बदरीपतये नमोऽस्तु। ध्यानस्थिताय सरसीरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु। सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय। शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोऽस्तु। व्यासोद्भवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण पुनराहितविग्रहाय नारायणाय बदरीपतये नमोऽस्तु। लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्यार्चिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु। नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोऽस्तु। गोविन्द माधव मुकुन्द नितान्तकान्त नाम प्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोऽस्तु। नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोऽस्तु। गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईजाय लोकगुरवे गरुडध्वजाय नारायणाय बदरीपतये नमोऽस्तु। कौमोदकी दर सुदर्शन नन्दकादि दिव्यायुध प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोऽस्तु। रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय शुभेक्षणाय शुद्धात्मने करणकार्यकृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु। प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे नतवत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोऽस्तु। स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः संजीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोऽस्तु। तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु। भो पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु सदैव मनः प्रसन्नम्। नित्यं मदीय रसनाग्ररसाङ्गणेऽस्मिन् नारायणाय बदरीपतये नमोऽस्तु। श्रीलक्ष्मीनारायणस्तोत्र। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्म। दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभ। गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतु वः पीतकौशेयकान्तम्। शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थेमलरेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। क्षीराम्बुराश्यादिवर्याड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। रक्तोत्पलाभावभपुर्धराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। अथ श्री पुरुषसूक्तम्। हरिः ॐ। सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं सर्वतः स्पृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत पुरुषः पादोऽस्येहा भवत पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो। अधिपूरुखः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्मादज्ञात् सर्वहूतः संभृतं प्रेखदाज्यं पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च ये तस्मादज्ञात् सर्वहूतः ऋचः सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च ये यत् पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तर्क्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् कल्पयन् यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्वहिः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यगुं तन्वाना अवधग्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। पद्मासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालनतत्पराय नारायणाय बदरीपतये नमोऽस्तु। ध्यानस्थिताय सरसीरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु। सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोऽस्तु। व्यासोद्भवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण पुनराहितविग्रहाय नारायणाय बदरीपतये नमोऽस्तु। लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्यार्चिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु। नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरे पतये नमोऽस्तु। गोविन्द माधव मुकुन्द नितान्तकान्त नाम प्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरे पतये नमोऽस्तु। नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरे पतये नमोऽस्तु। गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईजाय लोकगुरवे गरुडध्वजाय नारायणाय बदरे पतये नमोऽस्तु। कौमोदकी दर सुदर्शन नन्दकादि दिव्यायुध प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरे पतये नमोऽस्तु। रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय शुभेक्षणाय शुद्धात्मने करणकार्यकृते व्ययाय नारायणाय बदरे पतये नमोऽस्तु। प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे नतवत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरे पतये नमोऽस्तु। स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः संजीवकाय जनकाय च पालकाय नारायणाय बदरे पतये नमोऽस्तु। तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरी पतये नमोऽस्तु। भो पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु सदैव मनः प्रसन्नम्। नित्यं मदीय रसनाग्ररसाङ्गणेऽस्मिन् नारायणाय बदरी पतये नमोऽस्तु। श्रीलक्ष्मीनारायणस्तोत्र। चक्रं विद्यावरघटगदादर्पणं पद्मयुग्म दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभ गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतु वः पीतकौशेयकान्तम्। शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत् सुखानन्द विधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिवर्याड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभावभपुर्धराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम्। इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। अथ श्री पुरुषसूक्तम्। हरिः ॐ। सहस्रशीरेखा पुरुषः सहस्राक्ष्यः सहस्रपात् स भूमिं सर्वतः स्पृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत पुरुषः पादोऽस्येहा भवत पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्मादज्ञात् सर्वहूतः संभृतं प्रेखदाज्यं पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च ये तस्मादज्ञात् सर्वहूतः ऋचः सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन्। पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च जे यत् पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तर्क्षगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् कल्पयन् यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्वहिः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यगुं तन्वाना अवधग्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। पद्मासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालनतत्पराय नारायणाय बदरीपतये नमोऽस्तु। ध्यानस्थिताय सरसीरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु। सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोऽस्तु। व्यासोद्भवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण पुनराहितविग्रहाय नारायणाय बदरीपतये नमोऽस्तु। लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्यार्चिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु। नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोऽस्तु। गोविन्द माधव मुकुन्द नितान्तकान्त नाम प्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोऽस्तु। नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोऽस्तु। गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईजाय लोकगुरवे गरुडध्वजाय नारायणाय बदरीपतये नमोऽस्तु। कौमोदकीदर सुदर्शन नन्दकादि दिव्यायुध प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोऽस्तु। रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय शुभेक्षणाय शुद्धात्मने करणकार्यकृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु। प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे नतवत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोऽस्तु। स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः सञ्जीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोऽस्तु। तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु। भो पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु सदैव मनः प्रसन्नं नित्यं मदीय रसनाग्ररसाङ्गणेऽस्मिन् नारायणाय बदरीपतये नमोऽस्तु। श्रीलक्ष्मीनारायणस्तोत्र। चक्रं विद्यावरघटगदादर्पणं पद्मयुग्म दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभ गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुर्वतु वः पीतकौशेयकान्तम् शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिवर्याड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभावभपुर्धराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। अथ श्री पुरुषसूक्तम्। हरिः ॐ। सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं सर्वतः स्पृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत पुरुषः पादोऽस्येहाभवत पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्मादज्ञात् सर्वहूतः संभृतं प्रेखदाज्यं पशोस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च ये तस्मादज्ञात् सर्वहूतः ऋचः सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो ह जग्निरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च ये यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहु राजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तर्क्ष्यगुं शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् कल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इध्मः शरद्वहिः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यगुं तन्वाना अवधग्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः।